अहो खलु यशोदया नवकलाय चेतोहरं भवन्तमलमन्तिके प्रथममापिबन्त्या दृशा पुनस्तनभरन्निजं सपदि पाययन्त्या मुदा मनोहरतनुस्पृशा जगति पुण्यवन्तो जिताः। अहो खलु खास महाप्रणः यशोदया नवकलाय चेतोहरं. नवकलाय चेतोहरं is a compound word. भवन्तं भमहाप्रणः अलं भवन्तमलं अन्तिके भवन्तमलमन्तिके प्रथमं थास महाप्रणः आपिबन्त्या प्रथममापिबन्त्या दृशा. अहो खलु यशोदया नवकलाय चेतोहरं भवन्तमलमन्तिके प्रथममापिबन्त्या दृशा. पुनः विसर्ग changes to sudar. स्तनभरं is a compound word bhamah pranah. पुनस्तनभरं because of sandhi. Nijam stanabharan nijam because of sandhi. Anuswara changes to nudar. Sapadi payayantya मुदा मनोहर तनुस्पृशा is a compound word. जगति पुण्यवन्तः becomes पुण्यवन्तो because of sandhi. जिताः पुनस्तनभरन्निजं सपदि पाययन्त्या मुदा मनोहर तनुस्पृशा जगति पुण्यवन्तो जिताः. अहो खलु यशोदया नवकलाय चेतोहरं भवन्तमलमन्तिके प्रथममापिबन्त्या दृशा पुनस्तनभरन्निजं सपदि पाययन्त्या मुदा मनोहरतनुस्पृशा जगति पुण्यवन्तो जिताः. भवत्कुशलकाम्यया स खलु नन्दगोपस्तदा प्रमोदभरसङ्कुलो द्विजकुलाय किन्नाददात्. तथैव पशुपालकाः किमु न मङ्गलं ते निरे जगत्त्रितयमङ्गल त्वमिह पाहि मामामयात्. भवत्कुशलकाम्यया it's a compound word. भास महाप्रणः सह विसर्ग is dropped because of sandhi. खलु ख महाप्रणः स खलु नन्दगोपः is a compound word. विसर्ग changes to su there. तदा नन्दगोपस्तदा because of sandhi. प्रमोदभरसङ्कुलः is a compound word. Bhas mahapranah it becomes pramodabharasankulo because of sandhi. Dvijakulaya is a compound word. Kim na kinna because of sandhi. Anuswara changes to nu there. Adadat nadadat because of sandhi. Bhavat kushalakaamyaya sakhalu nandagopastada pramodabharasankulo dvijakulaya kinnadadat. तथा second thas महाप्रणः एव तथैव because of sandhi. पशुपालकाः is a compound word. विसर्ग changes to जिह्वामूलीय किमु. पशुपालकाः किमु because of sandhi. न मङ्गलं ते निरे मङ्गलं ते निरे because of sandhi. Anuswara changes to nu there. जगत्त्रितयमङ्गल is a compound word. त्वम् इह त्वमिह पाहि माम् आमयात् मामामयात्. तथैव पशुपालकाः किमु न मङ्गलं ते निरे जगत्त्रितयमङ्गल त्वमिह पाहि मामामयात्. भवत्कुशलकाम्यया स खलु नन्दगोपस्तदा प्रमोदभरसङ्कुलो द्विजकुलाय किन्नाददात्. तथैव पशुपालकाः किमु न मङ्गलं ते निरे जगत्त्रितयमङ्गल त्वमिह पाहि मामामयात्.